गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। पुरा हयग्रीव महासुरेण षष्ठान्धरान्दोऽत्यतकाण्ठकल्पे मित्रोन्मुख ब्रह्ममुखाधृतेषु वेदेष्वदीत्स कल्किलमत्स्यरूपम्। सत्यव्रतस्य त्रमिलातिबद्धुः नतीजले तत्पयतस्तदानीं कराञ्जलौ स्वञ्जलिताकृतिस्त्वम् अतृस्यताः कश्चन बालमीनः। क्षिप्तं जले त्वां सकितं विलोक्य निन्येऽम्बुपात्रेण मुनिस्वकेहं स्वल्पैरहोभिः कलिशीं च कूपं वापीं सरश्चान् असिषे विभो त्वम्। योगप्रभावाद् भवतान्ययैव नीतस्ततस्त्वं मुनिना पयोतिं मृष्टो मुना कल्पति दृक्षु मेढं सप्ताहमास्वेति वदन्नयासीः। प्राप्ते त्वदुक्ते हणिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सातमपारवारिणी उत्घूर्णमाणः शरणौ ययौ त्वाम्। धरान्त्वदादेशकरीमवाप्तां नौरूपिणीम् आरुरोस्तदा ते दत्कम्बगं प्रेषु सदेषु भूयः त्वमम्बुधेराविरभूर्महीयान्। जशाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीशदुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे धरणीं बबन्तुः। आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः। कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वदाख्यं मणुमाददानः क्रोधाद्धयग्रीवमभिद्रुतो भूः। स्वतुङ्गशृङ्गशतवक्षसं तं निभात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृते ददानः प्रभञ्जनाकारपदे प्रपायाः। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।